नमस्कार मित्राणि, शुभ संध्या। बहूनां निवेदनम् आसीत् OSSTT मध्ये ये प्रश्नाः आसन् तेषाम् एकवारं भवन्तः रिविजन् कारयन्तु इति, अभ्यासं कारयन्तु इति। अतः तेषाम् अनुरोधं स्वीकृत्य अद्य वयं 2016 तमवर्षे OSSTT मध्ये ये संस्कृतप्रश्नाः आसन् तेषाम् उपरि एव चर्चां कुर्मः, विश्लेषणं कुर्मः, जानीमः किमर्थं सम्यक् उत्तरमस्ति प्रत्येकविकल्पस्य। प्रारम्भं कुर्मः एव। ततः पूर्वं वदामि, CST निमित्तं बहवः प्रश्नानाम् अभ्यासः प्रतिदिनं सायंकाले चलति एव। गतदिने चतुर्थ अभ्याससत्रम् आसीत्। यदि भवन्तः तत् सर्वं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा द्रष्टुम् अर्हन्ति एव। सम्प्रति प्रारम्भं कुर्मः एव। 2016 OSSTT मध्ये ये संस्कृतप्रश्नाः आसन् तेषाम् एव चर्चां सम्प्रति कुर्मः। अत्र केवलं संस्कृतशिक्षण पुनश्च मनोवैज्ञानिकसम्बद्धीय ये प्रश्नाः सन्ति ते एव सन्ति, न तु अन्य प्रश्नाः। व्याकरण पुनश्च संस्कृतसाहित्यकवीनां योगदानं सम्पर्के भिन्न वीडियो एव भविष्यति। प्रारम्भं कुर्मः एव। प्रथम प्रश्नः अस्ति, आविष्कारपद्धतिः का? आविष्कारपद्धतिः इत्युक्ते का पद्धतिः? प्रायतः उत्तरं जानन्ति, ये केऽपि जानन्ति ते कमेण्ट् बाक्स् मध्ये लिखन्तु एव। आविष्कारपद्धत्याः अन्य नाम भवति आरोहपद्धतिः इति। अवगच्छन्तु, स्मरणे अपि स्थापयन्तु। आविष्कारपद्धत्याः अन्य नाम भवति आरोहपद्धतिः एव। आरोहपद्धतिः एव अपरं नाम भवति आविष्कारपद्धतिः। इतोपि एतस्य नाम भवति आगमनविधि इति। यतोहि भारते चलति आगमनविधि, केवलम् ओडिशा प्रदेशे एव चलति, उत्कलप्रदेशे एव चलति आरोहविधि इति। आरोहविधि पुनश्च अवरोहविधि पद्धतिद्वयं व्याकरणशिक्षादाने एव चलति, न तु अन्यत्र। एतयोः विधयोः यः स्रष्टा भवति स भवति अरस्तु। पुनश्च आरोहपद्धतिद्वारा यदि वयं पश्यामः चेत् व्याकरणशिक्षादानम् अस्माकं सरलं भवति। यतोहि आरोहपद्धतिः इत्युक्ते किं? नाम प्रारम्भिकसमये उदाहरणानाम् उपस्थापनम्। अतः उदाहरणानि प्रारम्भिकसमये भवन्ति, अतः छात्राः सानन्दं पठन्ति। अतः आरोहपद्धतिः अत्यन्तं सुविधाजनकं भवति छात्राणां कृते शिक्षादानं प्रदानार्थं वा छात्राणां कृते शिक्षादानार्थम्। आरोह अवरोह पद्धतिद्वयं भवति व्याकरणशिक्षणार्थं। प्रत्यक्षपद्धत्याः प्रयोगः प्रचलति अस्माकं गद्यशिक्षणे। परोक्षपद्धत्याः प्रयोगं भवति पद्यशिक्षणे। पद्यशिक्षणे अधिकाधिकापि वयं द्रष्टुं पारे अन्वयपद्धतिः इति भवति, किन्तु अतिरिक्तसाहित्यं यदि रूढि, प्रहेलिका, लोकवाणी एते विषयाः समागच्छन्ति खलु, तस्मिन् स्थाने परोक्षपद्धत्याः प्रयोगं कर्तुं शक्नुमः एव। पद्धतीनां सम्पर्के स्वतन्त्र वीडियो मया निर्मितः एव। भवन्तः तद् ऐ बटन् प्रति गत्वा अथवा प्ले लिस्ट् प्रति गत्वा द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति, आरोहपद्धतेः गुणरूपेण स्वीक्रियते। आरोहपद्धतिः जानन्ति एव, पुनश्च आरोहपद्धतितः एव प्रश्नः अस्ति। आरोहपद्धत्यां गुणरूपेण कः स्वीकरोति? पश्यन्तु, प्रत्येकेषु विधिषु केचन गुणाः भवन्ति, केचन दोषाः भवन्ति। अतः सर्वदा गुणान् दोषान् सम्यक् रूपेण द्रष्टव्यमेव। आरोहपद्धत्यां शिक्षादानं सुविधाजनकं भवति। प्रत्येकेषु विधिषु शिक्षादानं सुविधाजनकं भवति। प्रत्यक्ष भवतु, परोक्ष भवतु, अन्वय भवतु, अवरोह भवतु, आरोह भवतु, सर्वत्र शिक्षादानं सरलं भवति। कुत्रापि कष्टदायकं भवति इति न उल्लिखितः भवति। शिक्षाग्रहणम् आनन्ददायकं भवति। ये छात्राः भवन्ति ते शिक्षामपि आनन्देन कुर्वन्ति। एतदपि सम्यक् अस्ति। पाठ्ये समापनं न समयसापेक्षं। वाक्यं पश्यन्तु, एतद् वाक्यं किं नेगेटिव् दर्शयति। नाम गुण तु न भवति एव, समयेन समाप्तं न भवति, गुणः कदापि भवितुं न अर्हति। अतः अयं विकल्पः अत्रैव अशुद्धं भवति। मेधाविनः छात्राः विशेषतः हरणं कुर्वन्ति, एतदपि गुणः कदापि न भवति। इति पद्धतिः अस्ति अथवा विधिः अस्ति चेत् सर्वेषां कृते समानरूपेण भवेत्। केवलं मेधाविनः छात्राः सन्ति, ते एव हरणं कुर्वन्ति, अन्याः हरणं न करिष्यन्ति चेत् समस्या एव। अतः अयं विकल्पः अपि अशुद्धं भवति। प्रथम अथवा द्वितीयविकल्पेषु कश्चन एकः भवेत् एव। अत्र सम्यक् उत्तरं पश्यामः चेत् अत्र सम्यक् विकल्पः भवति द्वितीयविकल्पः। अस्माकं किम् उल्लिखितः अस्ति? शिक्षाग्रहणम् आनन्ददायकं भवति, सुविधाजनकं भवति। सत्यमेव, अत्र असत्यता नास्ति, किन्तु इतोपि तत्र शुद्धं किम् अस्ति? यदि आरोहपद्धतिद्वारा यदि वयं पाठयामः चेत् अस्माकं शिक्षाग्रहणं छात्राणां ग्रहणम् अत्यन्तम् आनन्ददायकं भवति। यतोहि प्रारम्भिकसमये उदाहरणानि आगच्छन्ति, उदाहरणानि तु श्रोतुं सर्वे इच्छन्ति। अतः अस्माकं अस्माकं शिक्षादानं कदाचित् कष्टकरं भवति, किन्तु छात्राणां शिक्षाग्रहणम् अत्यन्तम् आनन्ददायकं भवति। प्रारम्भिकसमये उदाहरणानि समागच्छन्ति अस्मात्, यतोहि
आरोहपद्धत्याः सोपानानां विषये यदि चर्चां कुर्मः चेत् कदाचित् सोपानविषये अपि प्रश्नं पृच्छति। प्रारम्भिकसमये भवति उदाहरणं, तदुपरान्त निरीक्षणं, पुनश्च नियमनिर्धारणम्, अन्ते अस्ति प्रयोगः इति वा मूल्याङ्कनम्। अवरोहपद्धत्याः एतस्य विपरीतं भवति। प्रारम्भिकसमये अवरोहपद्धत्यां किम् आगच्छति? नियमः, तदुपरान्त प्रारम्भिकसमये नियमनिर्धारणं, तदुपरान्त विश्लेषणम्, इत्युक्ते नियमस्य विश्लेषणं, व्याख्यानं, तदुपरान्त पुनश्च तृतीयसमागच्छति उदाहरणम्, अन्ते अस्ति प्रयोगप्रदर्शनम्। अस्तु एव, आरोहपद्धत्याः तु जनकविषये अपि जानन्ति एव। परवर्ती प्रश्नः अस्ति, प्रत्यक्षपद्धतेः कति सोपानानि सन्ति? प्रत्यक्षपद्धत्यां कति सोपानानि सन्ति? 5, 7, 6, 8। प्रत्यक्षपद्धतिसह एव प्रश्नः अस्ति। प्रत्यक्षपद्धत्यां सोपानानां संख्या यदि पश्यामः चेत् संख्या भवति प्रत्यक्षपद्धत्यां 5 सोपानानि सन्ति। हर्वटीये यत् पञ्चपद्धतिः अस्ति तत् आधृत्य एव 5 सोपानानि प्रत्यक्षपद्धत्यां प्रचलन्ति, किन्तु आधुनिककाले पञ्चपद्धत्याः व्यवहारं न कुर्वन्ति, पद्धतित्रयम् एव व्यवहारं कुर्वन्ति वा सोपानत्रयाणामेव व्यवहारं भवति। प्रारम्भिकसमये प्रस्तावना अथवा उपक्रमः, द्वितीयसमागच्छति उपस्थापनम्, इत्युक्ते विषय उपस्थापनम्, अन्ते अस्ति एव प्रस्तुतीकरणम् अथवा प्रयोगप्रदर्शनम्। एवं प्रकारेण सोपानत्रयम् अपि इदानीं शिक्षादानक्षेत्रे प्रचलति। यदि 3 अथवा 5 उभये इति समागच्छति चेत् तत्र किं चयनं करणीयं? 5 स्थाने 3 एव चयनं करणीयम्। यदि 5 इति भवति केवलं 3, 5 कुर्वन्तु। यदि 3 इति केवलं भवति तर्हि 3 एव कुर्वन्तु। अतः उभयमेव शुद्धं भवति, यदि उभयोः प्रयोगः भवति। प्रत्यक्षपद्धतिद्वारा कस्य शिक्षादानं प्रचलति इत्युक्ते गद्यशिक्षादानं प्रचलति, संशयः नास्ति। प्रत्यक्षपद्धतिद्वारा अस्माकं संस्कृतगद्यसाहित्यस्य शिक्षादानं भवति। अग्रे गच्छामः एव। प्रत्यक्षपद्धत्याः आरम्भः कः करोति? प्रोफेसर् वकील् महोदय एव प्रत्यक्षपद्धत्याः आरम्भं कृतवान्। शिक्षकः प्रश्नान् कृत्वा कस्मिन् सोपाने शिक्षादानकार्यं समापयति? सोपानानां विषये अत्र भवति। ह्यः एव अहं गद्यशिक्षादानसम्पर्के एव प्रस्तुतं कृतवान् आसं वीडियो। यदि तद् न दृष्टवान् चेत् गत्वा द्रष्टुम् अर्हन्ति। शिक्षकः प्रश्नान् कृत्वा, अतः सोपानानां विषये पुनरेकवारं स्मरणे स्थापनीयं। प्रारम्भिकसमये सोपानं किम् अस्ति? प्रस्तावना, द्वितीय अस्ति विषय उपस्थापनं, तृतीय अस्ति प्रयोगप्रदर्शनम् अथवा प्रयोगः इति। तत्र प्रयोगे किं भवति वा? प्रस्तुतीकरणे प्रारम्भिकसमये समागच्छति आदर्शवाचनम्, अनन्तरं अनुवाचनं, तृतीय अशुद्धिसंशोधनं, चतुर्थे काठिन्यनिवारणं। काठिन्यनिवारणनिमित्तमपि भिन्नभिन्नपद्धतयः सन्ति। उद्बोधनविधिः अस्ति, व्याख्या अस्ति, व्युत्पत्तिः अस्ति, भिन्नभिन्नपद्धतयः सन्ति अस्माकं। तदुपरान्त आगच्छति बौद्धप्रश्नः, अन्ते अस्ति प्रश्नकरणमेव, अनन्तरं गृहकार्यम्। अतः अत्र प्रश्नं पृच्छति शिक्षकः प्रश्नान् कृत्वा कस्मिन् सोपाने शिक्षादानं कार्यं समापयति, कस्मिन् सोपाने प्रश्नं करोति। पश्यन्तु, सोपानत्रयम् उपस्थापनम् अथवा प्रस्तावना, अत्र तु न आगच्छति एव प्रश्नकरणम्, अतः समाप्तिकालः भवति प्रयोगः, अतः अत्र सम्यक् उत्तरं भवति प्रयोगे इति। परवर्ती प्रश्नं पश्यन्तु। पञ्चमः प्रश्नः अस्ति, कः प्रत्यक्षपद्धत्याः दोषरूपेण स्वीक्रियते? प्रत्यक्षपद्धत्याः एव पुनः प्रश्नः अस्ति। इदानीं पर्यन्तम् अवरोहपद्धत्याः प्रश्नद्वयं, प्रत्यक्षपद्धत्याः प्रश्नद्वयम् इदानीं पर्यन्तं वयं दृष्टवन्तः। 5 प्रश्नाः सन्ति, तेषु भवन्तः पश्यन्तु 5 प्रश्नेषु एव आरोहतः प्रश्नद्वयं, प्रत्यक्षतः प्रश्नद्वयम् अभवत् इदानीं पर्यन्तं। कः प्रत्यक्षपद्धत्याः दोषरूपेण स्वीक्रियते? सरलात् कठिनं यावत् शिक्षादानं मेधावी छात्राणां कृते न उपयुक्ता, विद्यार्थिनः यथोचितं व्याकरणज्ञानं न भवति, सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। एतेषु दोषः कः अस्ति इति प्रायः यदि भवन्तः पश्यन्ति सर्वे दोषाः अत्र सन्ति एव सामान्यरूपेण, किन्तु यथा सरलात् कठिनं प्रति गच्छति इत्युक्ते सामान्य सरलसंस्कृतवाक्यं वदति, तदुपरान्त कष्टकरवाक्यं प्रति गच्छति। अतः एतत्तु सम्यक् अस्ति एव, अत्र संशयः नास्ति। मेधावी छात्राणां कृते उपयुक्तः, एतत्तु सत्यं भवति, एतत्तु गुणः एव भवति, अतः दोषः तु न भवति एव। अतः एतत्तु साक्षात् एव प्रारम्भिकसमये एव एतत् निष्कासनीयं। विद्यार्थिनां यथोचितं व्याकरणज्ञानं न भवति, व्याकरणज्ञानं तथा तु नास्ति। यदि भवन्तः सम्भाषणवर्गेषु गच्छन्ति संस्कृतभारत्याः, तत्र ते
सम्भाषणं पाठयन्ति प्रत्यक्षपद्धतिद्वारा पुनश्च मध्ये मध्ये अपि सामान्यव्याकरणज्ञानमपि प्रदानं कुर्वन्ति। अतः एतदपि गुणः भवति, अतः एतद् एषः विकल्पः अपि न भवति। सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। यदि दोषः पश्यामः चेत् प्रत्यक्षपद्धतिद्वारा सीमितकालमध्ये स्वल्पकालमध्ये अस्माकं शिक्षादानम् अथवा पाठ्यक्रमः समाप्तः भवति। चतुर्थविकल्पः एव सम्यक् समीचीनम् अत्र भवति। अन्ये प्रथमविकल्पत्रयः एव अशुद्धं वर्तते एव। पुनश्च प्रत्यक्षपद्धतिविषये स्पष्टतां न करोमि, यतोहि पूर्वमेव एतस्मिन् विषये उक्तवान्। अतः प्रत्यक्षपद्धत्याः दोषः भवति सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। एकवारं दोषाणां पुनश्च गुणानां विषये भवन्तः सम्यक् रूपेण पश्यन्तु, यतोहि प्रायः विकल्पाः समानरूपेण एव परिदृश्यन्ते। परवर्ती प्रश्नं प्रति गच्छन्तु। डेस् व्याकरणं श्रुतं। डेस् व्याकरणं श्रुतम्। घ्राणं, मुखं, श्रोत्रं, चक्षुः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं किं भवति? डेस् व्याकरणं श्रुतम्। अत्र समीचीनविकल्पः भवति मुखं व्याकरणं स्मृतम् इति। प्रायः समानरूपेण प्रश्नाः अपि भिन्नभिन्नपरीक्षासु समागच्छन्ति। यथा वेदाङ्गपुरुषस्य मुखं किं? तत्र वेदाङ्गपुरुषस्य मुखं व्याकरणम् इति भवति। अतः परीक्षकः भिन्नरीत्या प्रश्नान् प्रष्टुम् अर्हति। अतः अस्माकं कान्सेप्ट् क्लियर् भवेत्। अतः भवन्तः कान्सेप्ट् निमित्तम् अन्यविषयाः सन्ति, अन्य वीडियो सन्ति, तत्र गत्वा संस्कृतभाषायाः महत्त्वं वैशिष्ट्यं यदि पश्यन्ति चेत् तत्र अयं विषयः उल्लिखितः अस्ति। डेस् व्याकरणं स्मृतं, मुखं व्याकरणं स्मृतमेव। परवर्ती प्रश्नं प्रति गच्छामः। सप्तमः प्रश्नः अस्ति व्यावहारिकं व्याकरणं किम् उच्यते? यदस्माकं सम्प्रति व्यवहारेषु प्रचलति यद् व्याकरणं तद् व्याकरणं कीदृशव्याकरणं भवति? ऐन्द्रव्याकरणं, छद्मव्याकरणं, चान्द्रव्याकरणं, कौमारव्याकरणं। पश्यामः चेत् अत्र समीचीनः उत्तमः विकल्पः भवति व्यावहारिकं व्याकरणम् उच्यते छन्दव्याकरणम् इति। तृतीयविकल्पः एव व्यावहारिकं व्याकरणं छद्मव्याकरणम् इति उच्यते। व्याकरणं परम्पराविषये तु जानन्ति एव, तस्मिन् विषये अहं चर्चां न करोमि। व्याकरणशिक्षणस्य उद्देश्यं किम् अस्ति एतस्मिन् सन्दर्भे अपि अहं वीडियो निर्मितवान्। यदि न दृष्टवन्तः तर्हि ऐ बटन् मध्ये अस्ति एव, गत्वा द्रष्टुम् अर्हन्ति। व्याकरणशिक्षणस्य आवश्यकता किमर्थम् अस्ति, दोषाः सन्ति व्याकरणशिक्षादाने, एतस्मिन् सन्दर्भे स्वतन्त्र वीडियो अस्ति एव। अतः व्याकरणस्य एषा परम्परा अस्ति, ऐन्द्रव्याकरण, चान्द्रव्याकरण, कौमारव्याकरण, छन्दव्याकरण। अतः सम्यक् विकल्पः अत्र छन्दव्याकरणम् इति भवति एव। परवर्ती प्रश्नः अस्ति डॉक्टर भण्डारकर मतेन अनुवादपद्धतिः मुख्यतः कतिविधा? पुनश्च पद्धतिसम्पर्कात् एव प्रश्नः आगच्छति। जानन्ति एव डॉक्टर भण्डारकर एतस्य पूर्णनामं पश्यामः चेत् डॉक्टर गोपालकृष्ण भण्डारकरः इति भवति एव। अतः डॉक्टर भण्डारकर मतेन अनुवादपद्धतिः कतिविधा भवति? द्विविधा, त्रिविधा, चतुर्विधा, षड्विधा। समीचीनं विकल्पं ये जानन्ति वदन्तु एव। अत्यन्तं सरलः प्रश्नाः सन्ति एव। अत्र सम्यक् विकल्पः भवति भण्डारकर मतेन अनुवादपद्धतिः चतुर्विधा इति। मित्राणि, अत्रापि अस्माकं किञ्चित् ध्यानं भवेत् यत् अनुवादशिक्षणपद्धतिः पुनश्च अनुवादपद्धतिः उभयोः मध्ये प्रभेदः अस्ति। अनुवादं पश्यामः चेत् अनुवादं भवति द्विविधं। यत् केवलम् अनुवादः ट्रान्स्लेशन् भवति। एकमस्ति तत्र आगच्छति भावानुवादः, अन्यमेकमस्ति अनुकरणानुवादः, वर्णानुवादः, भावानुवादः, क्षम्यतां, वर्णानुवादः, द्वितीयमस्ति भावानुवादः। वर्णानुवादः इत्युक्ते प्रत्येकम् अक्षरं दृष्ट्वा यद् अनुवादः भवति तद् भवति वर्णानुवादः। भावानुवादः इत्युक्ते सम्पूर्णं विषयं पठति अनन्तरम् अनुवादं करोति, तत्र भावं केवलमेव अनुवादं भवति। अतः अनुवादविधिः द्विविधं भवति। किन्तु व्याकरण अनुवादपद्धतिः इत्युक्ते तत् शिक्षादानपद्धतिः अस्माकम् अस्ति, तद् भवति चतुर्विधा इति। के च ते वर्तन्ते? प्रारम्भिकसमये आगच्छति मातृभाषाविधिः, तदुपरान्त पुस्तकविधिः, दुभाष्यविधिः, अन्ते अस्ति तुलना एवं अनुवादश्च। एवं प्रकारेण भण्डारकर मतेन अनुवादपद्धतिः चतुर्विधा भवन्ति। अनुवाद इत्युक्ते अत्र ट्रान्स्लेशन् मेथड् द्वारा शिक्षादानं प्रचलति। यथा अस्माकं उत्कलप्रदेशे संस्कृतं पाठयति, सम्पूर्णं ट्रान्स्लेशन् कृत्वा एव पाठयामः। अतः भण्डारकर मतेन अनुवादपद्धतिः मुख्यतः चतुर्विधा भवति एव। अस्तु, अग्रे पश्यामः। परवर्ती प्रश्नं गच्छामः। परोक्षपद्धतिः कुत्र प्रचलति? पद्धतिसम्पर्के पुनः प्रश्नः एव अस्ति। अधिकाधिकपद्धतिसम्पर्कात् एव आगच्छति प्रश्नः। परोक्षपद्धतिः कुत्र प्रचलति? गद्य, व्याकरणे, पद्य, अन्वय। पश्यन्तु अत्र किं भवति, वाक्यः इति न भवति, व्याकरणं कदाचित् भवेत्। गद्यशिक्षणे प्रत्यक्षपद्धत्याः प्रयोगः, तथैव पद्यशिक्षणे अन्वयपद्धत्याः प्रयोगः। अन्वयशिक्षणम् इति किमपि नास्ति एव। अन्वयशिक्षा पद्यशिक्षणार्थमेव अन्वयपद्धत्याः प्रचलनं भवति।
अन्वयशिक्षादानं चलति। अतः अयं विकल्पः न भवति, गद्यशिक्षणमपि न भवति। वाक्यशिक्षणे इति न भवति, वाक्यशिक्षणं भाषाशिक्षणे एव गच्छति, वाक्यशिक्षणं व्याकरणशिक्षणमपि कदाचित् सम्भवति। अतः समुचितविकल्पः अत्र भवति। परोक्षपद्धतिः कुत्र प्रचलति इत्युक्ते पद्यशिक्षणे एव चलति। अत्रापि संशयः भवति, छात्राः कन्फ्यूस् भवन्ति अधिकाधिकः, बहुत्रापि जनाः अपि कन्फ्यूस् भवन्ति। कथं पद्यशिक्षणार्थम् अन्वयपद्धतिः प्रचलति, पुनः परोक्षपद्धतिः इति किमर्थं? पश्यन्तु, सम्पूर्णं पद्यम् इत्युक्ते अन्वयपद्धतिद्वारा चलति, किन्तु पद्यक्षेत्रे केचन तादृशाः विषयाः भवन्ति, यथा प्रहेलिका भवति। इदानीं प्रहेलिकानां मध्ये गूढरहस्यं तत्र उल्लिखितं भवति। अतः पद्यशिक्षा प्रहेलिका भवतु, अथवा यथा ओडियाभाषायां रूढिः अस्ति, रूढिपाठनार्थम् एतादृशविषयः पाठनार्थं किं भवति, पद्यशिक्षण परोक्षपद्धत्याः प्रयोगः चलति। पद्यशिक्षणार्थम् अन्वयपद्धतिः प्रचलति कविताशिक्षादानार्थं, किन्तु पद्यस्य कश्चन अंशः प्रहेलिका भवतु, रूढि, एतादृशः विषयः पाठनार्थं परोक्षपद्धत्याः प्रयोगः अधिकाधिकः भवति एव। परवर्ती प्रश्नः अस्ति, जलबिन्दुनिपातेन क्रमशः पूर्यते किम्? अत्यन्त सरलः प्रश्नः अस्ति एव। नवमी कक्षायाः सुभाषितम् इति यदि पुस्तकं भवन्तः पश्यन्ति, तत्र अयं विकल्पः अस्ति एव। सम्पूर्णश्लोकम् एकवारं श्रावयामि। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः, सकर्म सर्वविद्यानां धनस्य च धर्मस्य च। अतः अत्र समुचितविकल्पः भवति घटः इति। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। परवर्ती प्रश्नं पश्यामः। परवर्ती प्रश्नः अस्ति, किं चयनात्मकश्रवणस्य अन्तर्गतं भवति? श्रवणकौशलसम्पर्कात् एव प्रश्नः अस्ति। श्रवणकौशलं तु जानीमः एव, श्रवणकौशलं द्विविधम् अस्ति, चयनात्मकश्रवणं, सामान्यश्रवणं। चयनात्मकश्रवणे के समागच्छन्ति, सामान्यश्रवणे के समागच्छन्ति। तदुपरान्त् यदि भवन्तः वीडियो द्रष्टुम् इच्छन्ति तर्हि उपरि ऐ बटन् मध्ये अस्ति, यत्र श्रवणकौशलसम्पर्के सम्पूर्णरूपेण अहं चर्चां कृतवान्। तत्सम्बन्धीय PDF अपि अहं सर्वत्र प्रेषितवान्। यदि भवन्तः तद् द्रष्टुम् इच्छन्ति तर्हि टेलिग्राम मध्ये प्रविशन्तु, ततः भवन्तः प्राप्स्यन्ति। चयनात्मकश्रवणस्य अन्तर्गतं भवति नूतनशब्दग्रहणं, बहुवारं श्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणं। चयनात्मकश्रवणस्य एतेषु कः अन्तर्गतः भवति? अत्र सम्यक् विकल्पः भवति नूतनशब्दग्रहणं। समुचितविकल्पः भवति नूतनशब्दग्रहणं, चयनात्मकश्रवणस्य अन्तर्भुक्तः भवति। अन्ये सामान्यश्रवणस्य एव अन्तर्भुक्तः। परवर्ती प्रश्नः अस्ति, सम्प्रति कौशलानां सन्दर्भात् एव प्रश्नाः सन्ति। किं भाषणकौशलं न भवति? अधस्तनेषु भाषणकौशलं किं न भवति? उच्चारणशिक्षणं, भाषणदक्षता, सम्भाषणाभ्यासः, भावग्रहणीयता। पश्यन्तु, भाषणकौशलं द्वितीयं कौशलम् अस्ति। अत्र किम् अस्ति? अभिव्यक्त्यात्मककौशलं वर्तते। श्रवणकौशलं पुनश्च पाठनकौशलं भावग्रहणात्मककौशलं भवति, किन्तु भाषणकौशलं भवति भाव अभिव्यक्त्यात्मककौशलं। भाषणकौशले यदि पश्यामः चेत् उच्चारणशिक्षणं समागच्छति, भाषणदक्षता समागच्छति, अन्ते सम्भाषणाभ्यासः भवति। अतः सम्यक् रूपेण पश्यामः चेत् अत्र समुचितविकल्पः भवति भावग्रहणीयता। भावग्रहणीयता एव भाषणकौशलस्य अंशः न भवति। अतः अत्र समुचितविकल्पः भावग्रहणीयता इति भवति। परवर्ती प्रश्नः अस्ति, अनौपचारिकं श्रवणं किम्? जानीमः एव, श्रवणस्य एव कश्चन अन्तर्भुक्तः एव अस्ति, श्रवणकौशलस्य भागः अस्ति अनौपचारिकं श्रवणम्। अनौपचारिकं श्रवणम् इत्युक्ते किम्? विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धी, एकाग्रचित्तं, शब्दप्रदूषणं विना श्रवणं, पर्याप्तश्रवणं। समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र कदाचित् एतेषाम् अभ्यासः भवन्तः बहुवारं पूर्वमपि कृतवन्तः इति चिन्तयामि। अनौपचारिकं श्रवणम् इत्युक्ते किम्? अनौपचारिकश्रवणम् इत्युक्ते विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धीयाः। यदि वयं तत्र अनौपचारिकं श्रवणम् इति वदामः, यथा अहं मम पाठनकाले भिन्नभिन्नविषयाणाम् उदाहरणम् अत्र उपस्थापयामि, तदेव भवति अनौपचारिकं श्रवणं। तत्सर्वं भवन्तः शृण्वन्ति एव, तदेव वर्तते अनौपचारिकं श्रवणं। परवर्ती प्रश्नः अस्ति, पद्यशिक्षादानस्य विशिष्टम् उद्देश्यं किं? क्षम्यतां, पद्यशिक्षादानस्य विशिष्टम् उद्देश्यम् अस्माकं किं भवति? श्लोकावृत्तिः, रसस्वादनं, बोधशक्तेः उत्पादनं, समीक्षात्मकभावस्य उन्मेषः। एतस्य सन्दर्भे किञ्चित् वाक्यं एकं वक्तुम् इच्छामि। कश्चन नाम वाट्सप् द्वारा पृष्टवती, काचित् पृष्टवती एव, क्षम्यताम्।
तत्र रसस्वाद इति नास्ति, तत्र अर्थ अवबोध इति पद्यशिक्षणस्य उद्देश्यं भवति। पश्यन्तु, भिन्न भिन्न गैड् मध्ये भिन्न भिन्न उत्तराणि भवन्ति, अतः भवन्तः सर्वदा समीचीनम् उत्तरं प्राप्तुं पुस्तकानाम् अवलोकनम् एव कुर्वन्तु। पद्यशिक्षादानस्य यदि पश्यामः चेत् विशिष्टम् उद्देश्यं भवति रसस्वादनं। पद्ये यद् रस अस्ति, तत्र यः छन्दयुक्तः अस्ति अथवा तत्र यत् अलङ्कारः अस्ति, तत्सर्व प्राप्ति एव अस्माकं रसस्वादनम् एव भवति। अतः अत्र विकल्पः भवति पद्यशिक्षणस्य विशिष्टम् उद्देश्यम् अस्ति रसस्वादनम्। यतोहि आवृत्ति इत्यादयः तु अंशः न भवन्ति कदाचित् अस्माकम्, अतः सम्यक् उत्तरं रसस्वादनम् इति भवति। परवर्ती प्रश्नः अस्ति, 15 प्रश्नः अस्ति, 15 संख्यात्मकः प्रश्नः अस्ति। गद्यशिक्षादानस्य सामान्यम् उद्देश्यं किम्? गद्यशिक्षादानस्य सामान्यम् उद्देश्यं किम्? साहसोत्पादनं, कथोपकथनं, शब्दानुशीलनम्, उच्चपठनम्। यथा पद्यशिक्षणस्य उद्देश्यम् अस्माकं किम् आसीत्? रसस्वादनं, तथैव गद्यशिक्षादानस्य मुख्यम् उद्देश्यम् अथवा सामान्यम् उद्देश्यम् एतेषु कः नास्ति। गद्यशिक्षणसम्पर्के ह्यः एव वीडियो निर्मितवान् आसम्। यदि तद् न दृष्टवन्तः, उपरि ऐ बटन् मध्ये अस्ति एव, गत्वा द्रष्टुम् अर्हन्ति। गद्यशिक्षादानस्य सामान्यम् उद्देश्यं किम्? अत्र पश्यामः चेत् समुचितविकल्पः भवति शब्दानुशीलनं। शब्दानां ज्ञानम् अपि अस्माकम् आवश्यकम्, अतः समुचितविकल्पः अत्र भवति शब्दानुशीलनं। व्याकरणस्य अपि भिन्ननाम किम् इति पृच्छति कदाचित्। व्याकरणस्य पर्यायनाम भवति शब्दानुशीलनम्। अतः कन्फ्यूस् न भवेयं। गद्यशिक्षादानस्य सामान्य उद्देश्यं शब्दानुशासनम् इति वक्तुं। शब्दानुशीलनं तत्र व्याकरणस्य शब्दानुशासनं। 16 प्रश्नः अस्ति, पृथिव्यां भाषाणाम् आद्य वाङ्मयः प्रकाशः कः? इत्युक्ते प्रारम्भिक साहित्यग्रन्थः अथवा ग्रन्थः कः भवति? पृथिव्यां भाषाणां, पृथिव्यां ये केऽपि भाषाः सन्ति, या कापि भाषा सन्ति, तासां भाषाणां प्रारम्भिकं वाङ्मयप्रकाशः कः भवति? आरण्यकं, रामायणम्, उपनिषद्, वेदः। अत्यन्त सरलः प्रश्नः, जानीमः वयं सर्वे अपि। चतुर्थविकल्पः वेदः एव अस्माकं पृथिव्यां भाषाणाम् आद्य वाङ्मयप्रकाशः भवति। परवर्ती प्रश्नः अस्ति, कः वाक्यपद्यकारः इति? पाणिनि, पतञ्जलि, कार्त्यायनः, भर्तृहरि। व्याकरणशिक्षणसन्दर्भात् एव प्रश्नः अस्ति। वाक्यपद्यकारः कः भवति? तत्र समुचितविकल्पः भवति भर्तृहरिः इति। भर्तृहरिः इतोपि नाम प्रसिद्धविषयाः सन्ति, यथा शतकत्रयम् इत्युक्ते नीतिशतकं, वैराग्यशतकं, पुनश्च शृङ्गारशतकम्। इतोपि संस्कृतव्याकरणस्य महत्त्वपूर्णपुस्तकमस्ति वाक्यपद्यकारः, तस्य अपि रचयिता वर्तन्ते एव। परवर्ती प्रश्नं पश्यन्तु, त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतं? 1954, 56, 55, 57। पश्यामः चेत् अत्र समुचितविकल्पः भवति 1956 तमवर्षे, क्षम्यताम्। अतः त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतं भवति? 1954, 56, 55, 57। समुचितविकल्पः 1954 भवति। तस्मिन् काले एव मुदालियर् आयोगः अथवा यत् माध्यमिकशिक्षा आयोगः आगच्छति, स एव तत्र त्रिभाषासूत्रं नाम प्रणयनार्थम् एव आदेशं ददाति। ततः एव त्रिभाषासूत्रम् इत्युक्ते एका मातृभाषा भवेत्, द्वितीये मातृभाषायाः अनन्तरं प्रारम्भिकसमये मातृभाषायाः अनन्तरं तत्र द्वितीयभाषा नाम संस्कृतम्, अथवा यदि संस्कृत इतर प्रदेशाः सन्ति, नाम हिन्दी इतर प्रदेशाः सन्ति, क्षम्यतां, प्रारम्भिकसमये त्रिभाषासूत्रविषये इतोपि किञ्चित् स्पष्टतां करोमि। प्राथमिकभाषा तत्र भवेत्, हिन्दी प्रदेशः अस्ति चेत् तत्र प्रारम्भिकभाषा मातृभाषा, प्रत्येकेषु प्रदेशेषु प्रारम्भिकमातृभाषा तत्र लोकल् लाङ्ग्वेज्। द्वितीये यदि हिन्दीराष्ट्रः अस्ति चेत्, हिन्दीराष्ट्रे इत्युक्ते हिन्दीप्रदेशः अस्ति चेत् तत्र द्वितीयभाषा संस्कृतम् अथवा इतोपि कापि शास्त्रीयभाषा भवेत्, अन्यथा तस्मिन् स्थाने भवन्तः आङ्ग्लभाषां संस्थापयितुम् अर्हन्ति। किन्तु हिन्दी इतरभाषा प्रदेशेषु तत्र द्वितीयभाषा आङ्ग्लभाषा अथवा अन्य कापि भाषा भवितुम् अर्हति एव। तथैव तृतीयभाषा, त्रिभाषा अस्ति, तृतीयभाषास्थाने किं भवितुम् अर्हति? तृतीयभाषास्थाने प्रारम्भिकसमये तृतीयभाषास्थाने हिन्दी प्रदेशेषु आङ्ग्लभाषा अथवा संस्कृतभाषा भवेत्, या भाषा प्रथम अथवा द्वितीय मध्ये न स्यात्। तृतीयभाषास्थाने तत्र निश्चयेन हिन्दी इतर प्रदेशानां कृते कापि एका भारतीयभाषा अथवा शास्त्रीयभाषा अथवा संस्कृतभाषा भवेत्, या भाषा पूर्वं कुत्रापि न भवेत्। अग्रे गच्छामः।
चाणक्यादि प्रणीतं किं शास्त्रं सामाजिक मूल्यबोधस्य जागरणं करोति? गीतिशास्त्रं, नीतिशास्त्रं, रीतिशास्त्रं, भक्तिशास्त्रं। पश्यामः चेत् अत्र समुचित विकल्पः भवति। चाणक्यादीनां शास्त्रम् इत्युक्ते चाणक्यस्य किं शास्त्रं वर्तते? नीतिशास्त्रं भवति। नीतिशास्त्रं चाणक्यस्य इदानीमपि समाजाय मूल्यबोधं प्रदानं करोति, जनानां मनस्थिरं करोति, सन्मार्गम् अपि तेषां कृते प्रदर्शयति। समुचित विकल्पः चाणक्यादि प्रणीतं सामाजिक मूल्यबोधस्य जागरणार्थं नीतिशास्त्रमेव सम्यक् विकल्पः अत्र भवति। परवर्ती प्रश्नः अस्ति मार्क्स् मुल्लर् महोदयेन 1857 मीते ख्रीष्टाब्दे कस्य प्रकाशनं कृतम्? यजुर्वेदस्य। पश्यामः चेत् अत्र समुचित विकल्पः भवति ऋग्वेदस्य। मार्क्स् मुल्लर् महोदय 1857 तम ख्रीष्टाब्दे ऋग्वेदस्य एव प्रकाशनं कृतवान् एव। परवर्ती विकल्पं प्रति गच्छामः। श्लोकस्य अन्वयः कः? श्लोकः अस्ति चेत् श्लोकस्य अन्वयः कः भवति? कवितायाः अर्थप्रकाशः, गद्यरूपेण प्रकाशः, पदानां सन्धिविच्छेदः, समस्तपदविभक्तीनां निरूपणम्। ये केऽपि जानन्ति समुचितम् उत्तरं विकल्पम् अधोभागे स्थापयन्तु एव। श्लोकस्य अन्वयः भवति गद्यरूपेण प्रकाशः। गद्यरूपेण प्रकाशः एव श्लोकस्य अन्वयः भवति। यतोहि तत्र श्लोके किं भवति? तत्र कर्ता, क्रिया, कर्म, पुनश्च समापिका क्रिया एते सर्वे भिन्न भिन्न एव रूपेण भवन्ति। तत्र यः लेखकः भवति स्वस्य चिन्तनानुगुणम् एतत् सर्वं संस्थापयति, किन्तु तद् अन्वयं यदा कुर्मः, अन्वय इत्युक्ते सज्जीकृत्य यदा स्थापयामः, गद्यरूपेण यदा प्रकाशनं कुर्मः, तस्य भावं स्वयमेव आगच्छति। अतः श्लोकस्य अन्वयः नाम गद्यरूपेण प्रकाशः एव। परवर्ती प्रश्नः अस्ति सूत्रं किम्? सूत्रम् इत्युक्ते किम्? विश्लेषणं, विक्षिप्तस्य संक्षेप्तः, संक्षिप्तस्य विक्षेप्तः, व्याख्या। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सूत्रम् इत्युक्ते किम्? अत्र समुचित विकल्पः भवति विक्षिप्तस्य संक्षेपः एव। विशालरूपेण अत्र उल्लिखितः अस्ति, तस्य लघुकरणम् एव विक्षिप्तस्य संक्षिप्तः भवति। यथा इको यणाचि, इक प्रत्ययस्थाने यण् प्रत्ययः आगच्छति। अत्र विशालकायं वाक्यं भवति, किन्तु इको यणाचि पंच वर्णामध्ये एव तत्र सम्पूर्ण सारं तत्र भवति। अतः सूत्रम् इत्युक्ते किं? विक्षिप्तस्य संक्षेपः भवति एव। परवर्ती प्रश्नः अस्ति 23 प्रश्नसङ्ख्या। कविता शिक्षादानकाले खण्डान्वय पद्धतेः आदौ किं कार्यं? खण्डान्वय पद्धत्यां प्रारम्भिकसमये वयं किं पश्यामः? कर्तृपदनिरूपणं, कर्मपदनिरूपणं, क्रियापदनिरूपणं, पदानां पृथक्करणं। समुचित विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। कविता शिक्षादानकाले नाम पद्य शिक्षादानार्थं तु पद्धतिद्वयम् एव वर्तते। कविता शिक्षादानार्थम् एका पद्धतिः अस्ति खण्डान्वय, अन्य एका पद्धतिः अस्ति दण्डान्वय। दण्डान्वय गद्यरूपेण साक्षात् परिप्रकाशनं करोति, किन्तु खण्डान्वय किं करोति? प्रश्नोत्तरात्मकं निष्कासयति। अतः खण्डान्वय पद्धत्यां प्रारम्भिकसमये अस्माकं किं कार्यम्? अत्र समुचित विकल्पं यदि वयं पश्यामः चेत् प्रारम्भिकसमये कर्तृपदनिरूपणं। प्रारम्भिक अस्माकं प्रश्नः क्रियापदं स्वीकृत्य कर्तृपदं कः अस्ति तस्य निरूपणं करणीयमेव भवति। अतः सम्यक् विकल्पः कर्तृपदनिरूपणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। 24 प्रश्नसङ्ख्या भवति। परवर्ती प्रश्नः अस्ति पाठदानकाले कस्मिन् विषये विशेषतः धातव्यम्? सन्धिविषयं पाठयामः तस्मिन् समये अस्माकं मुख्यतः कुत्र ध्यानं भवेत्? विशेषतः कुत्र अस्माकं ध्यानं भवेत्? स्वरविज्ञानविषये, उद्देश्य विधिविषये, विग्रहवाक्यविषये, उपसर्गविषये। यदा सन्धि पाठयामः तस्मिन् काले अस्माकं कुत्र ध्यानं भवेत्? अत्र समुचित विकल्पः भवति सन्धि पाठदानकाले स्वरविज्ञानविषये। स्वराणाम् उच्चारणं पुनश्च व्यञ्जनवर्णानाम् उच्चारणं छात्रः कथं करोति तत्रैव अस्माकम् अधिकाधिक ध्यानं भवेत् एव। समुचित विकल्पः अत्र भवति स्वरविज्ञानविषये इति। परवर्ती प्रश्नं प्रति गच्छन्तु। ह्यूरिस्टिक् प्रणाली भवति। ह्यूरिस्टिक् प्रणाली कीदृशी एका प्रणाली अस्ति? सूत्राणां मुखस्थीकरणाय सः अधिकं बलं ददाति, प्राक्सैद्धान्तिकज्ञानाय बलं ददाति, अथवा उदाहरणमाध्यमेन संज्ञानिरूपणं कारयति, भाषासाहित्य अध्ययनकाले व्याकरणशिक्षादानं प्रचलति। ह्यूरिस्टिक् प्रणाली इत्युक्ते का प्रणाली अस्ति? अत्र ये केऽपि समुचितम् उत्तरं जानन्ति वक्तुम् अर्हन्ति एव। ह्यूरिस्टिक् प्रणाली कीदृशी प्रणाली अस्ति? पश्यामः चेत् अत्र समुचित विकल्पः भवति प्राक्सैद्धान्तिक ज्ञान अवगमनम् एव भवति ह्यूरिस्टिक् प्रणाली।
परवर्ती प्रश्नं पश्यन्तु। कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। अत्यंत सरलः प्रश्नः, डायरेक्ट प्रश्न एव आगच्छति। अवशिष्टि मध्ये अत्र सिचुएशन प्रश्न एकः अपि न भवति। कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। पुराणस्य, संगीतस्य, साहित्यस्य, भारतस्य। समुचितं विकल्पं पश्यामः चेत् अत्र भवति भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। परवर्ती प्रश्नः अस्ति संस्कृतस्य भाषा परिवार सम्पर्कात् प्रश्नः अस्ति। संस्कृतस्य नामन् शब्दः जर्मनी भाषायां किम्? संस्कृत भाषायां नामन् इति शब्दः अस्ति, तत् जर्मनी भाषायां किं भवति? नामिन्, नामिन्, नेम, नाम। नाम तु ओडिया भाषायाम् अभवत् एव, नेम तु आङ्ग्लभाषया अभवत्, अतः सम्यक् विकल्पः अत्र भवति लाटिन् भाषया नामिन् इति आगच्छति चेत् अत्र एव सम्यक् विकल्पः भवति NAMEN इति। प्रथमविकल्पः एव अत्र समुचीनं भवति एव, समीचीनं भवति। अतः प्रथम विकल्प जर्मनी भाषायां संस्कृतस्य नामन् शब्द जर्मनी भाषायां नामिन् इति आगच्छति एव। परवर्ती प्रश्नः अस्ति मूल्याङ्कन परीक्षण मूल्याङ्कन सन्दर्भात् एव। परीक्षणं द्विविधम्, एकमस्ति मौखिकम्, अन्यम् एकं किम्? यत् परीक्षणं भवति तद् द्विविधं जानीमः वयमेव। एकं मौखिकम् अस्ति, अन्यम् एकं किम्? अन्यम् एकम् अस्ति लिखितम् इति। यतो हि कथितं पश्यन्तु एतदपि मौखिकं चलति, भाषितम् अपि किं भवति? एतदपि मौखिकं चलति। वर्णितम् इत्युक्ते अन्य केन द्वारा एव वर्णनम् इति अत्र बोधयति। अत्र समुचित विकल्पः भवति लिखितम् इति। परीक्षणं द्विविधम्, एकं मौखिकम्, अन्यम् एकं लिखितम् एव। परवर्ती प्रश्नं पश्यन्तु। कस्मिन् वर्षे ओडिशा सर्वकारेण प्राथमिक शिक्षकाणां कृते संस्कृते प्रशिक्षणं पुनः आरब्धम्? प्रश्नः अस्ति कदा संस्कृत शिक्षकाणां कृते पुनः एकवारं कस्य आरम्भः अभवत् इत्युक्ते संस्कृत प्रशिक्षणस्य आरम्भः अभवत् एव। 2010, 2013, 2011, 2012। समुचितं विकल्पं ये जानन्ति वक्तुम् अर्हन्ति एव। विषयेऽस्मिन् किञ्चित् स्पष्टतां करोमि एव। पश्यन्तु प्रारम्भिकसमये किं भवति? 2010 तमवर्षे RTE आगच्छति। RTE अनुगुणम् अत्र किम् उल्लिखितं भवति? यत् त्रिभाषासूत्रम् अवश्यं चालनीयम् इति। अतः 2010 तमवर्षे एतस्य प्रारम्भः न भवति। 2011 तमवर्षे एव षष्ठीकक्षातः संस्कृतस्य प्रारम्भः भवति। अनन्तरं तदुपरान्त 2012 तमवर्षे जगन्नाथ विश्वविद्यालये संस्कृत शिक्षाशास्त्र विभागस्य प्रारम्भः भवति। तस्मिन् समये एव प्रचलति, प्रायः समानरूपेण सप्तमीकक्षातः अपि आरम्भः भवति। अनन्तरं 2013 तमवर्षे प्राथमिकशिक्षकाणां कृते प्रशिक्षणस्य प्रारम्भः भवति। सम्यक् विकल्पः तदेव अस्ति 2013 इति। परवर्ती प्रश्नं गच्छन्तु। अन्तिमप्रश्नः अस्ति लिखन प्रणाली छात्राणां किं वर्धयति? लिखन प्रणाली छात्राणां कस्य वर्धनं करोति? श्रवणशक्तेः वर्धनं, स्मरणशक्तेः वर्धनं, पठनशक्तेः वर्धनं, भाषणशक्तेः वर्धनं। ये केपि जानन्ति सम्यक् उत्तरं वक्तुम् अर्हन्ति। अत्यन्तं सरलः प्रश्नः एव आसन् एव। लिखन प्रणाली छात्राणां स्मरणशक्तेः वर्धनम् एव करोति। छात्राः यदि यत् पठामः, यत् शृणुमः, श्रवण अपेक्षया पठनं सुकरं भवति, पठन अपेक्षया लेखनेन स्मरणशक्तिवर्धनं भवति। अतः अत्र सम्यक् विकल्पः भवति स्मरणशक्ति इति। एवमेव अनुपातः अस्ति। श्रवण अपेक्षया पठनेन ज्ञानप्राप्तिः भवति अधिकं, पठन अपेक्षया लेखनेन अधिकाधिक ज्ञानप्राप्तिः भवति, स्मरणशक्ति अपि वर्धनं भवति। अतः सम्यक् विकल्पः अत्र स्मरणशक्तिः इति। मित्राणि, एतेव अद्यतन अस्माकं केचन विषयाः आसन्, पुनश्च प्रश्नाः अपि आसन्, येषां सम्पर्के चर्चां कृतवन्तः। पुनः मिलामः, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।